इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। अद्य नवदिल्ली नगरे जीएसटी परिषदः 56तमं सम्मेलनं समारभत। भारतस्य भविष्यम् अभिलक्ष्य जीएसटी परिष्कारेषु विचारणा भविष्यति इति अपेक्ष्यते। सेमिकॉन इंडिया सम्मेलनस्य द्वितीये दिने प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्याः यशोभूमौ सेमीकण्डक्टर क्षेत्रस्य विशेषज्ञैः सह संवादः कृतः। विदेशमन्त्री डॉ एस जयशंकरः तथा च जर्मनी देशस्य विदेशमन्त्री जोहान डेविड वार्डफुल अद्य नवदिल्ली नगरे भारत जर्मनी सहयोग विषये यूरोपीय संघेन सह सम्बन्धानां च विषये सफलां चर्चां कृतवन्तौ। भारतीय ऋतु विभाग अद्य हिमाचल जम्मू कश्मीर पंजाब हरियाणासु च अतिवृष्टेः पूर्वानुमानम् अभिलक्ष्य रेड अलर्ट इति संचेतना प्रकटिता। अपि च हॉकी प्रतिस्पर्धायां भारतम् अद्य बिहार राज्यस्य राजगीर नगरे पुरुष एशिया कप प्रतियोगितायां दक्षिण कोरिया देशेन सह स्पर्धिष्यते। अथ वार्ताः विस्तरेण। अद्य नवदिल्ली नगरे जीएसटी परिषदः 56तमं सम्मेलनं समारभत। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः अस्य सम्मेलनस्य अध्यक्षतां करोति। भारतस्य भविष्यम् अभिलक्ष्य जीएसटी परिष्कारेषु अस्मिन् सम्मेलने विचारणा भविष्यति इति अपेक्ष्यते। सम्मेलने करमानानां तर्कसंगतीकरणम् अनुपालनं सरलीकरणं च इति विषयेषु चर्चा भविष्यति। केन्द्रीय वित्त राज्यमन्त्री पंकज चौधरी दिल्ली गोवा हरियाणा जम्मू कश्मीर मेघालय ओडिशा राज्याणां मुख्यमन्त्रिणः अस्मिन् सम्मेलने उपस्थिताः सन्ति। अरुणाचल प्रदेशस्य बिहारस्य मध्यप्रदेशस्य तेलंगाना राज्याणां च मुख्यमन्त्रिणः मणिपुरस्य राज्यपालः अनेकेषां राज्यानां केन्द्रशासित प्रदेशानां च वित्तमन्त्रिणः अपि अस्मिन् सम्मेलने भागं गृह्णन्ति। वार्ताहरैः सह वार्तालापं कुर्वन् आन्ध्रप्रदेशस्य वित्तमन्त्री पी केशवः अवदत् यत् तस्य दलं केन्द्रसर्वकारेण प्रस्तावितानां जीएसटी क्षेत्रस्य प्रमुखानां परिष्काराणां समर्थनं करिष्यतीति। सः अवदत् यत् अधिकांशाः परिष्काराः सामान्यजनानां निर्धनानां च साहाय्यं करिष्यन्तीति। श्रीकेशवः अवदत् यत् संस्काराः देशस्य अर्थव्यवस्थायाः अपि विस्तारं करिष्यन्ति। From Andhra Pradesh, we are supporting the major reforms in the GST sector which are being proposed by Government of India. Most of them are going to help the common man and poorest of the poor. They are coming from the food sector, education, health, steel, cement, textiles, all the reforms which are being proposed by the Government of India to bring down the burden on the common man. प्रधानमन्त्री नरेन्द्र मोदी गतमासे स्वतन्त्रता दिनोत्सवस्य भाषणे वस्तु सेवा करः कथं राष्ट्राय लाभप्रदः भवेत् इत्यस्मिन् विषये अवधानं दत्तवान् आसीत्। श्रीमोदी जीएसटी इत्यस्य अन्तर्गतं भाविनां परिष्काराणां महत्त्वम् अधोरेखाङ्कितवान्, येन सामान्यजनाः कृषकाः मध्यमवर्गः एसएसएमई इत्येतेभ्यः लाभः भविष्यति। आवश्यकवस्तूनां करस्य न्यूनीकरणं स्थानीय विक्रेतृभ्यः उपभोक्तृभ्यश्च आश्वस्तिं च प्रदातुं दीपावली दिने जीएसटी परिष्काराः क्रियान्विताः भविष्यन्ति। पिछले 8 साल से हमने जीएसटी का बहुत बड़ा रिफॉर्म किया, पूरे देश में टैक्स के बर्डन को कम किया और 8 साल के बाद समय की मांग है कि हम एक बार उसको रिव्यू करें। हमने एक हाई पावर कमेटी को बिठा करके रिव्यू शुरू किया, राज्यों से भी विचार विमर्श किया। हम नेक्स्ट जनरेशन जीएसटी रिफॉर्म्स लेकर के आ रहे हैं। ये दिवाली के अंदर आपके लिए तोहफा बन जाएंगे। सेमिकॉन इंडिया 25,200 द्वितीये दिने प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्याः यशोभूमौ सेमीकण्डक्टर क्षेत्रस्य विशेषज्ञैः सह संवादः कृतः। तेन प्रदर्शनीनाम् अवलोकनं कृत्वा सेमीकण्डक्टर इत्यनेन सम्बद्धानां विविधानां उत्पादानां परियोजनानां च अवलोकनं विहितम्। अस्मिन्नवसरे सूचना प्रौद्योगिकी मन्त्री श्री अश्विनी वैष्णवः उपस्थितः आसीत्। श्रीमोदी अद्य मध्याह्ने सेमिकॉन इंडिया इत्यस्य गोलमेज सम्मेलने अपि भागम् अकरोत्। सीईओ गोलमेज सम्मेलने विश्वस्य उद्योग जगतः महान्तः नेतारः समायाताः आसन्। त्रिदिनात्मकस्य अस्य सम्मेलनस्य उद्घाटनं ह्यः प्रधानमन्त्रिणा नरेन्द्रमोदिना कृतमासीत्।
अस्मिन्नवसरे प्रधानमन्त्री नरेन्द्र मोदी अद्य केन्द्रीय मन्त्रिणा अश्विनी वैष्णवेन लिखितं एकं लेखमपि प्राकटयत् यस्मिन् भारतस्य रूपान्तरकारिणी सेमीकण्डक्टर यात्रा प्रकाशिता। सः अवदत् यत् सेमिकॉन इंडिया शिखर सम्मेलनं 25,200तमम् अस्याः यात्रायाः निरन्तरतां प्रदर्शयति। विदेशमन्त्री डॉ एस जयशंकरः तथा च जर्मनी देशस्य विदेशमन्त्री जोहान डेविड वॉडेफुल अद्य नवदेहली नगरे भारत जर्मनी सहयोग विषये यूरोपीय संघेन सह तेषां सम्बद्धानां विषये सफलां चर्चां कृतवन्तौ। उभयपक्षौ राजनैतिक सहयोगस्य सुरक्षायाः रक्षायाः प्रकृतेः भावि प्रौद्योगिकीनां विषये अपि जनानां मध्ये आदानप्रदान विषये मतानाम् आदानप्रदानम् अकुर्वन्। जर्मनदेशस्य समकक्षीयेन सह संयुक्त वार्ताहर सम्मेलने डॉ जयशंकरः अवदत् यत् उभौ पक्षौ क्षेत्रीय वैश्विक बहुपक्षीय विषयेषु विचाराणाम् आदानं प्रदानं च अकुरुताम्। डॉ जयशंकरः उक्तवान् यत् सः उभयोः देशयोः मध्ये व्यापारम् अभिलक्ष्य आशान्वितः अस्ति। भारत जर्मनी देशयोः मध्ये द्वैपाक्षिक व्यापारः गतवर्षे प्रायः 50 बिलियन इति यूरो मुद्रां यावत् अभवत् इति अपि सः अधोरेखितवान्। We are marking 25 years of strategic partnership, 50 years of scientific cooperation, almost 60 years of cultural agreements, and more than a century of business interactions. We would also be preparing for a fruitful intergovernmental consultations later. India and Germany have a strong history of multilateral cooperation, which I'm confident will be further advanced through our talks today. डॉ जयशंकरः एतस्य सहभागित्वस्य वर्धनाय उद्योगेन सह इतोपि निकटतया सम्बद्धानाम् आवश्यकता अस्ति इति विषये अवधानं दत्तवान्। सः द्वयोः देशयोः मध्ये सक्रियतया अन्तरिक्ष सहयोगस्य अन्वेषणस्य महत्त्वम् अपि अधोरेखाङ्कितवान्। डॉ जयशंकरः अवदत् यत् उभय पक्षयोः मध्ये चर्चासु हरित हाइड्रोजन, हरित ऊर्जा, जैव इन्धनादीनि क्षेत्राणि अपि अन्तर्भवन्ति। डॉ जयशंकरः इदमपि अवदत् यत् छात्राणां प्रवर्धनाय लघु विद्यालय महाविद्यालय भ्रमणार्थं निःशुल्क वीजा विषये अपि पक्षद्वयं सहमतं वर्तते। सः इतोपि अधोरेखाङ्कितवान् यत् व्यूहात्मक स्वायत्तायुक्तं बहुध्रुवीय विश्वम् अद्यतनस्य वैश्विक प्रतिसन्धिं प्रत्युत्तरं दातुं सर्वाधिकम् उपयुक्तं वर्तते। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। भारतीय जनता पार्टीति दलेन अद्य कांग्रेस नेता पवन खेड़ा इत्येषः द्वयोः मतदान परिचय पत्रयोः संस्थापनार्थम् आक्षिप्तः। नवदिल्ल्यां भाजपा मुख्यालये वार्ताहरान् सम्बोधयन्ती शाजिया इल्मी उक्तवती यत् श्रीखेड़ा इत्यस्य सहैव तस्य पत्न्याश्च पार्श्वे द्वे परिचयपत्रे स्तः। सा एतदपि अवदत् यत् कांग्रेस नेता राहुल गान्धी देशस्य सामान्य जनानामुपरि दोषान् आरोपयति, किन्तु स्वस्य मूलदलस्य विषये मौनं धारयति। वार्ताहरान् सम्बोधयन्ती सा अग्रे अवदत् यत् कांग्रेस दलं लोकतन्त्रस्य किञ्चिदपि चिन्तां न करोतीति। सा दोषिणः विरुध्य उचित कार्याचरणाय निर्वाचनायोगात् उच्चस्तरीय अन्वेषणार्थं याचनाम् अपि विहितवती। केन्द्रीय गृहमन्त्री अमित शाहः अद्य छत्तीसगढ़स्य कर्रेगुट्टुलु पर्वते ऑपरेशन ब्लैक फॉरेस्ट इत्यस्य सफलताम् अभिलक्ष्य सीआरपीएफ छत्तीसगढ़ आरक्षकान्, डीआरजी कोब्रा कार्मिकान् च सम्मानितवान्। छत्तीसगढ़ तेलंगाना सीमायां कुरुगुट्टुल पर्वतेषु आयोजिते नक्सल विरोधे अस्मिन् बृहत् अभियाने सुरक्षा सैनिकाः 31 कुख्यातान् नक्सल आतंकवादीन् व्यापादितवन्तः। अस्मिन् वर्षे एप्रिल मासस्य 21 दिनाङ्कात् मे मासस्य 11 दिनाङ्कपर्यन्तम् इदम् अभियानम् अचलत्। हॉकी क्रीडायाम् अद्य भारतं साउथ कोरियां विरुध्य पुरुषाणाम् एशिया कप प्रतियोगितायाः सुपर 4 इत्यस्मिन् स्पर्धायां क्रीडिष्यति। तत्रैव ऋतुविभागेन हरियाणा हिमाचल पञ्जाबादिषु रेड अलर्ट इति सञ्चेतना प्रकटिता इति वार्ताः।